स्नपयामि। అమ్మవారి మీద ఉన్నటువంటి పండ్లను తీసి తీర్థంగా వేసేయండి. स नः परिषदति दुर्गाणि विश्वानादेव सिन्धं दुरिताद्यग्निः प्रपद्ये सुनरसि नरसे नमः। अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनयाय शक्योः अस्माकं भवत्यविददातनूनां भृतनाथितगुं सहमानमग्रमग्निं भुवे मा परमासभस्तातु। स नः पर्षदति दुर्गाणि विश्वा शान्तिः। ओम कालरात्रे नमः। ओम कलाधारायै नमः। ओम रूपसौभाग्यदायिन्यै नमः। ओम वाग्देव्यै नमः। ओम वरारोहायै नमः। ओम वाराह्यै नमः। ओम वारिजासनायै नमः। ओम चित्राम्बरायै नमः। ओम चित्रगन्धायै नमः। ओम चित्रमाल्यविभूषितायै नमः। ओम कान्तायै नमः। ओम कामप्रदायै नमः। ओम वन्द्यायै नमः। ओम विद्याय हंसासनाय नमः। ओम नीलगन्धायै नमः। ओम ब्रह्म विष्णु शिवात्मिकाय नमः। नानाविविध అగరబత్తులు వెలిగించండి. అగరబత్తులు తీసుకోనండి. అగరబత్తులు వెలిగించండి. ప్రత్యక్ష దీపం ఉల్టా వేయద్దు. ప్రత్యక్ష దీపం దర్శయామి. వెలుగుతున్న దీపాలకు నమస్కారం చేసుకోండి. ప్రత్యక్ష దీపం దర్శయామి. ధూపదీపానంతరం సిద్ధాచమనీయం సమర్పయామి. మా పరిపాతయా सुमनसगन्धित सुन्दरि माधवि चन्द्र सहोदरि हेममयी मुनिगणवन्दित मोक्षप्रदायिनि मञ्जुलभाषिनि वेदने जय जय रूपिणि वेदमयी क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदन कामिनि धान्यलक्ष्मि सदपालय मां श्रीधान्यलक्ष्मि सदपालय मां। आनन्दीतमङ्गलनिराजनदीपं दर्शयामि। पापात्मां पापसम्भवात् त्राहि मां कृपया देवा शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं। తెలుగే మర్చిపోతున్నారు. మాకే గుర్తు రాదు. జ్ఞాన Thank you. देवी शरणमनाथमहोत्सवाङ्गत्वेन अष्टमदिवसे श्री सरस्वती माता देवतां तस्या सरस्वती माता देवता प्रीत्यर्थं दादानं दादानं सृजमानस्य यजमानयोगेन श्रीमोत्रिमदा గోత్రాపరస్య గోత్రాపరాయ మీ గోత్రామ మంత్రాల ఉచ్చారణ చేసుకోండి. అర్థ కామ మోక్షాది చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం విద్యా ఉద్యోగ వ్యాపార ఆదిదైవిక ఆదిభౌతిక తాపత్రయ నివారణ అర్థం దేవి తత్వేన అష్టమదివసే శ్రీ సరస్వతి దేవత పరిపూర్ణ అనుగ్రహ ఫల సిద్ధ్యర్థం సామూహిక కుంకుమార్చన మంత్రత్రయాన్ని ప్రారంభించాలి. ఓం యో వేదానాహం బ్రహ్మణో వేదాన్ అమృతరాం తదాపరేం తస్మై యా బ్రహ్మాదాయ ఏకం తదాం తదః దైవే దైవమహే దేవరామ మంత్ర ఉచ్చారణ చేసుకోండి అందరూ. श्रीकृष्ण कावेरी भगवत्पादसन्निधौ अस्मिन् वर्धमानस्य व्यवहारिका चान्द्रमाने श्रीप्रभवादि षष्टिसंवत्सराणां ये श्रीविश्वावसो नाम संवत्सरे दक्षिणायने शरदृतौ आश्वीजमासे शुक्लपक्षे सप्तम्यायां वासरः वासरस्थो शुभवासरे शुभनक्षत्रे शुभयोग शुभकरण एवं विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमहिलाण्डकोटि ब्रह्माण्डनायके भगवतो देवदेवोत्तमस्य वीर्या विजया अभया आयुः आरोग्य ऐश्वर्या अभिवृद्ध्यर्थं धर्म अर्थ काम्या मोक्षादि चतुर्विधा फला पुरुषार्थ सिद्ध्यन्ते दिनदिनाभि वृद्ध्यर्थं श्रीवाग्देवता परिपूर्ण अनुग्रह कृपा कटाक्ष सिद्ध्यर्थे श्रीमहासरस्वती प्रीत्यर्थे कुंकुमार्चना पूजाम् अहं करिष्ये। नमः। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमात्रे नमः। ॐ ऐं ह्रीं श्रीं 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 श्रीमात्रे नमः। ॐ जातवेदसे सुनवामसो मम रात्रियतो निदहादिवे वैरोचने करुणमले दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुदरसिदरसे नमः। अग्ने त्वं पारयानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा भूश्च पृथ्वी बहुलान उर्वी भवालोकायतनयाय संयोः विश्वानि नो दुर्गः जातवेदस्तिर्धन्नावासुरितादिवर्षे अग्ने अत्रिवन्नासाधुनासुरसात् शरपरिषदविदुर्गाणि विश्वाक्षामादेवो विदुर्गातिज्ञः प्रत्याशिलमेभ्यो अध्वरे सनामुक्तहोत्सारं यस्सन्ति स्वाञ्चाग्नेतरं विप्रयस्वाभ्यन्तास्मै श्री नमः। ॐ श्रीं श्री नमः। ॐ श्रीं श्री नमः। ॐ श्रीं श्री नमः। ॐ श्रीं श्री नमः। ॐ हिरण्यवर्णां धरणीं सुवर्णरथसहस्रजां चित्रां हिरण्मयीं लक्ष्मीं ध्यातवेद यस्यां हिरण्यं विद्धेयं कामश्वं पुरुषानहम् अश्वभोर्वां प्रथमध्यानं हस्तिनाथं प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी सदाम् कांसस्मितां हिरण्यप्राकारामार्ध्रां दुरस्ते वृत्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहोपह्वये आदित्यवर्णे तपसोनिनाथा वनस्पतिस्थवरक्षादबिल्वः तस्य बलानि तपसानुदन्तमायान्तरायाश्च बाह्या अलक्ष्मीः देवधनः कीर्तिश्च मणिना सह साधुर्भूतास्मिराश्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे शुक्तिवासां मलाध्यष्टां मलक्ष्मीमिहोपह्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्री श्रियतां यशः कर्तमेन प्रजाभूता महि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्त स्निग्धादे चिक्ले तव समे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ध्यातवेद ममावह आभ्यां यः करिणीं यस्तीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ध्यातवेद मम। विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ शान्ति शान्ति। सर्वेभ्यो महावीरेभ्यो भागवतात् पृथिव्याः हेरार्धस्तर्षिः पूर्वो देवता।